नमस्ते सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी भूतपूर्वमन्त्री पूर्वविधानसभा अभिव्यक्ता UDF समायोजकश्च श्री PP तङ्गच्चन् महोदयः दिवङ्गतः अस्ति। न्यूमोनिया श्वासकोशसम्बन्धित अणुबाधा रोगाभ्याम् आलुवा राजगिरि आतुरालये सः प्रविष्टः आसीत्। शुक्रवासरे सायङ्काले सार्धचतुर्घण्टा समये एव सः मृतः। स्वयं 77 वयस्कः आसीत्। भौतिकसंस्कारकर्म रविवारे सायङ्काले 3 समये नेडुम्बाश्शेरी याकोबाय सुर्यानी देवालये अभवत्। स्वयं महाशयः AK आण्टनी मन्त्रिसभायां कृषिविभागे मन्त्रिपदम् अलञ्चकार। कृषिकार्यार्थं विद्युच्छक्तिः निःशुल्करूपेण दातुम् अस्य मन्त्रिपदसमये एव निश्चयः कृतः आसीत्। एर्णाकुलं तृश्शूर् मण्डलयोः परस्परं बन्धितुं पद्धतिम् आविष्कृतायाः अळिक्कोड् मुनम्बं सेतोः निर्माणे सञ्जातप्रयासाः अन्तं गच्छति। भूमिलाभार्थसम्बन्धिव्यवहारे न्यायालयात् अनुकूलविधिः अजायत। अतः कर्मविलम्बविरामं सम्भवेत् इति ET टैसन् MLA प्रास्तौत्। अळिकोड् देशस्य भूसम्पादनं कर्मप्रवर्तनानि च 9वीं शतमिदं पूर्णः अस्ति। मुनम्बभागे एव कर्मविघ्नाः भूमिलाभाश्च सञ्जाताः अशक्यत। अस्य प्रतिबन्धानि एव न्यायालयस्य निर्णये अनुकूलानि सञ्जातानि। किफ्बी पद्धत्याम् अन्तर्भाव्य एव सेतोः निर्माणप्रवर्तनम्। धन्यवादः।